चान्यपि गुम्फनानि विगलद्गर्वाणि शर्वाणि ते स्तोतुं त्वां परिफुल्लनीलनलिन श्यामाक्षि कामाक्षि मां वाचालीकुरुते तथापि नितरां त्वत्पादसेवादरः तापिञ्चस्तबकत्विषे तनुभृतां दारिद्र्यमुद्रात्विषे संसाराख्यतमोमुषे उररिपोर्वामागसीमाजुषे कम्पातीरमुपेयुषे कवयतां जिह्वाकुटीं जग्मुषे विश्वत्राणपुषे नमोऽस्तु सततं तस्मै परं ज्योतिषे ये सन्ध्यारुणयन्ति शङ्करजटाकान्तारचन्द्रार्भकम् सिन्दूरन्ति च ये पुरन्दरवधूसीमन्तसीमान्तरे पुण्यं ये परिपक्वयन्ति भजतां काञ्चीपुरे माममी पायासु परमेश्वरप्रणयिनी पादोद्भवाः कांसवः कामाडम्बरपूरया शशिरुचा कम्रस्मितानां त्विषा कल्लोलितं तन्वते कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते कामाक्षीण पराक्रमप्रकटनं सम्भावयन्ती दृशा श्यामाक्षीरसहोदरस्मितरुचि प्रक्षालिता शान्तरा वामाक्षी जनमौलिभूषणमणि वाचा परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मना मानवे सीमा शून्यकवित्ववर्षजननी या कापि कादम्बिनी माहारातिमनोविमोहनविधौ काचित्तमः कन्दली कामाक्ष्या करुणाकटाक्षलहरी कामाय मे कल्पताम् प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् कालिन्दीलहरी दशां प्रकटयन् कम्रां नभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः तन्द्राहीनसमाननीलसुषमैः तारुण्यलीलागृहैः तारानाथकिशोरलाञ्छितकचैः ताम्रारविन्देक्षणैः मातः संश्रयतामनो मनसि च प्रागल्भ्यनाडिन्धमैः कम्पातीरचरैर्घनस्तनभरैः पुण्याकुरैः शाङ्करैः नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति तेजः सञ्चयपाटवेन किरणा नुष्णत्युते मुष्णति काञ्ची मध्यगतापि दीप्तिजननी विश्वान्तरे जृम्भते काचिच्चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका कान्तैकेशरुचां
वर्षापत्रितम् कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्ची मध्यमहामणिर्विजयते काचित् कृपाकन्दली। समानकान्तिवदना नाकादिराजस्तुता मूकानामपि कुर्वती सुरधुनी नीकाशवाग्वैभवम्। श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् एका पुण्यपरम्परा पशुपतेराकारिणी राजते। जाता शीतलशैलतः सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्र संस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुकेलनं वितनुते नैश्चल्यमाबिभ्रति कम्पाया सटसीं निकापि तटिनी कारुण्यपातो मयि। ऐक्यं येन विरच्यते हरतनौ दम्भावकुम्भाविके रेखायकचसीं निशेखरदशां नैशाकरी गाहते औन्नत्यं मुहुरेति येन स महान्येनासखः सानुमान् कम्पातीरविहारिणा सशरणाः तेनैव धाम्ना वयम्। पक्षोश्च स्तनयोः श्रिया श्रवणयोर्बाहोश्च मूलं स्पृशन् उत्तंसेन मुखेन च प्रतिदिनं द्रुह्यन् पयोजन्मने माधुर्येण गिरां गतेन मृदुनां हंसाङ्गनां ह्रेपयन् काञ्चीसीं निचकास्ति कोऽपि कविता सन्तानबीजाङ्कुरः। खण्डं चान्द्रमसंवतं समनिशं काञ्चीपुरे खेलनं कालायश्च वितस्करे तनुरुचिं कर्णे जपे लोचने तारुण्योष्मनकम्पचं स्तनभरं जङ्घास्पृशं कुन्तलं भाग्यं देशिकसञ्चितं मम कदा सम्पादयेदम्बिके। तन्वानं निजकेलिसौधसरणिं नैसर्गिकीनां गिरां केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम् अम्भोमञ्चन झुञ्झुकिञ्चन भजे काञ्चीपुरी मण्डनं पर्यायच्च विपाकशासनमनेः पौष्पेशवं पौरुषम् आलोके मुखपङ्कजे च दधति सौधाकरीं चातुरीं चूडालङ्क्रियमाणपङ्कजवनी वैरागमप्रक्रिया मुग्धस्मेरमुखी घनस्तनतटे मूर्छालमध्याञ्चिता काञ्चीसीमनिकामिनी विजयते काचित् जगन्मोहिनी। यस्मिन्नम्ब भवत्कटाक्षरजनी मन्देऽपि मन्दस्मितज्योत्स्ना संसपिता भवत्यभिमुखीतं प्रत्यहो देहिनं द्राक्षामाक्षिकमाधुरी मदभर क्रीडाकरी वैखरी कामा
कामाक्षी स्वयमातनोत्यभिसृतिं वामेक्षणेव क्षणम् कालिन्दी जलकान्तयस्सितरुचिः स्वर्वाहिनी पादसी प्रौढत्वातरुचः स्फुटाधरमहो लौहित्यसन्ध्योदये माणिक्योपलकुण्डलांशुशिखिनि व्यामिश्रधूमश्रियः कल्याणैकभुवः कटाक्षसुषमाः कामाक्षी राजन्ति ते कलकलरणकाञ्ची काञ्ची विभूषणमालिका कचभररसच्चन्द्रा चन्द्रावतंस सधर्मिणी कविकुलगिरः श्रावं श्रावं मिलत्पुलकाङ्कुरा विरचितशिरः कम्पा कम्पातटे परिशोभते सरसवचसां वीची नीची भवन् मधुमाधुरी हरितभुवना कीर्तिर्मूर्तिः मनोभवजित्वरी जननि मनसो योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्चीभूषे कटाक्षतरङ्गितम् भ्रमरितसरित्कूलो नीलोत्पलप्रभया भया नतजनतमः खण्डे तुण्डीरसीम्नि विजृम्भते अचलतपसामेकः पाकः प्रसूनशरासन प्रतिभटमनोहारी नारीकुलैकशिखामणिः मधुरवचसो मन्दस्मेरा मतङ्गजगामिनः तरुणिमजुषस्तापिञ्चाभाः तमः परिपन्थिनः कुचभरलता कुर्युर्भद्रम् कुरङ्गविलोचनाः कलितकरुणाः काञ्चीभाजः कपालिमहोत्सवाः कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडा चूडाल कुन्तलबन्धुराः रुचिररुचिभिस्तापिञ्च श्री प्रपञ्चनचुञ्जवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतयः काञ्चीलीलविधौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविधये भूयासुर्मे कुरङ्गविलोचनाः कुसुमविशिखराते रक्ष्णां कुतूहलविभ्रमाः कबलिततमस्काण्डाः तुण्डीरमण्डलमण्डनाः सरसिजवनी सन्तानाः अरुन्तुदशेखराः नयनसरणेर्नेदीयां सह कदानुभवन्ति मे तरुणजलदश्यामाः शम्भोस्तपः फलविभ्रमाः अचरममिषुं दीनं मीनध्वजस्य मुखश्रिया सरसिजभुवो यानं म्लानं गतेन च मञ्जुना त्रिदश सदसामन्नं खिन्नं गिरा च वितन्वती तिलकयति सा कम्पातीरं त्रिलोचनसुन्दरी जननि भुवने शङ्क्रम्येऽहं कियन्तमनेहसं कुपुरुषकरभ्रष्टैः दुष्टैर्धनैरुदरं हरिः
तरुणकरुणे तन्द्राशून्ये तरङ्गयलोचने नमति मयि ते किञ्चित् काञ्चीपुरी वणिदीपिके मुनिजनमनः पेटीरत्नम् स्फुरत्करुणानटी विहरणकलागेहम् काञ्चीपुरी मणिभूषणम् जगति महतो मोहव्याधेः नृणां परमौषधम् पुरहरदृशां साफल्यं मे पुरः परिजृम्भताम् मुनिजनमनोधां मे वचोमय जाह्नवी हिमगिरितटः प्राग्भाराय अक्षराय परात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचन त्रितय सरसक्रीडा सौधाङ्गणाय नमो नमः। मरकतरुचां प्रत्यादेशम् महेश्वरचक्षुषाम् अमृतलहरीपूरं पारं भवाख्यपयोनिधेः सुचरितफलं काञ्चीभाजो जनस्य पचेलिवम् हिमशिखरिणो वंशस्यैकं वतं समुपास्महे प्रणमनदिनारम्भे कम्पानति सखिताकगे सरसकवितोन्मेषः पूषा सतां समुदञ्चितः प्रतिभटमहाप्रौढः प्रोद्यत् कवित्वकुमुद्वतीं नयति तरसा निद्रामुद्रां नगेश्वरकन्यके शमितजडिमारम्भा कम्पातटी निकटे चरी निहतदुरितस्तोमा सोमार्धमुद्रितकुन्तला फलितसुमनो वाञ्छा पाञ्चायुधि परदेवता सफलयतु मे नेत्रे गोत्रेश्वर प्रियनन्दिनी मम तु धिषणा पीड्या जाड्यादिरेक कथं त्वया कुमुदसुषमा मैत्री पात्री वतंसितकुन्तलां जगति शमितस्तम्भां कम्पानदीनिलयामसौ श्रयति हि गलत्तन्द्रा चन्द्रावतं सधर्मिणी परिमलपरिपाकोद्रेकं पयोमुजिकाञ्चने शिखरिणि पुनर्द्वैधीभावं शशिन्यरुणातपम् अपि च जनयन् कम्बोः लक्ष्मीम् अनम्बुनिकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे चकास्ति पराक्रमः पुरदमैतुर्वामोत्सङ्गस्थलेन रसज्ञया सरसकविता भाजा काञ्चीपुरोदरसीमया तटपरिसरैर्निहारात्रेः पजोभिरकृत्रिमैः इमिव न तुलामस्मच्छेतो महेश्वरि गाहते नयनयुगलीमास्माकीनां कदानुफले गृहीं विदधति गतो व्याकुर्वाणा गजेन्द्रचमत्क्रिया मरकतरुचो माहेशाना घनस्तननमृताः सुकृतविभवा प्राञ्चः
काञ्चीवतं सधुरन्धराः मनसि जयशः पारम्पर्यं मरन्दझरी सुवां कविकुलगिरां कन्दं कम्पानदीतटमण्डनं मधुरललितं मत्कं चक्षुर्मणिषि मनोहरम् पुरविजयिनः सर्वस्वं तत्पुरस्कुरुते कदा शिथिलिततमो लीलां नीलारविन्दविलोचनां दहनविलसत्पालां श्रीकामकोटिमुपास्महे करधृतलसच्छूलां कालारिचित्तहरां परां मनसि जकृपालीलां लोलालकामलिकेक्षणाम् कलालीलाशाला कविकुलवचः कैरववनी शरज्योत्स्नाधारा शशधर शिशुश्लाघ्यमुकुटे पुनीतेन कम्पा पुलिनतटसौहार्दतरला कदा चक्षुर्मार्गं कनकगिरिधानुष्कमहिषे नमस्तान्नम्रेभ्यः स्तनगरिमगर्वेण गुरुणा दधानेभ्यश्चूडाभरणम् अमृतस्यन्दिशिशिरम् सदा वास्तव्येभ्यः सविधभुवि कम्पाख्यसरिते यशो व्यापारेभ्यः सुकृतविभवेभ्यः रतिपतेः असूयन्ते काचिन् मरकतरुचो नागिमुकुटे कदम्बं चुम्बन्ते चरणनखचन्द्रांशुपटलैः तमो मुद्रां मित्रावयतु मम काञ्चीनिलयना हरोत्सङ्गः श्रीमन् मणिगृहमहादीपकलिका अनाद्यन्ता काचित् सुजननयनानन्दजननी निरुन्धाना कान्तिं निजरुचिविलासैर्जलमुजां स्मरारे सारल्यं मनसि जनयन्ति स्वयमहो कलत्कम्पा शम्पा परिलसति कम्पा परिसरे सुधाडिण्डीरश्रीः स्मितरचिषु तुण्डीरविषयम् परिष्कुर्वाणासौ परिहसितनीलोत्पलरुचिः स्तनाभ्यामानम्रा स्तमकयतु मे काङ्क्षिततरुं दृशामैशानीनां सुकृतफलपाण्डित्यगरिमा कृपाधारा द्रोणी कृपणधिषणाना प्रणमतां निहन्त्रे सन्तापं निगममुकुटोत्तं सकलिका परा काञ्चीलीला परिचयवती पर्वतसुता गिरां नीवे देवी गिरिशपरतन्त्रा विजयते कवित्वश्रीकन्दः सुकृतपरिपाटी हिमगिरेः विधात्री विश्वेषां विषमशरवीरध्वजपटी सखी कम्पानद्याः पदहसितपाथोजयुगली पुराणी पायान्नः पुरमथन साम्राज्यपदवी दरिद्राणां मध्ये तरदलितदापिञ्च सुषमाः स्तनाभोगक्लान्ताः तरुणहरिणां काङ्कितकजाः हराधि
मनसो नरीनर्तु प्रौढा वदनकमले वाक्यलहरी चरीचर्तु प्रज्ञा जननी जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा क्षणाते कामाक्षि भ्रमर सुषमा शिक्षणगुरुः कटाक्षव्याक्षेपो मम भवतु मोक्षाय विपदां नरीनर्तु स्वैरं वचनलहरी निर्जरपुरी सरिद्वीचीनीचीकरण पटुरास्ये मम सदा पुरस्तान् मे भूयः प्रशमनपरस्तान् मम रुजां प्रचारस्ते कम्पातटविहृति सम्पादिनि दृशोः इमां याञ्चामूरीकुरु सपदि दूरीकुरु तमः परीपाकं मत्वं सपदि बुधलोकं च नय माम् उदञ्चन्ती काञ्चीनगरनिलये त्वत्करुणया समृद्धा वाग्धाटी परिहसितमाध्वी कवयताम् उपादत्ते मारप्रतिभटजटाजूढ मुकुटी कुटीरोल्लासिन्याः शतमखतटिन्या जयपटी श्रियं विद्यां दद्या जननि नमतां कीर्तिममितां सुपुत्रान् प्रादत्ते तव जगिति कामाक्षि करुणा त्रिलोक्यामाधिक्यं त्रिपुरपरिपन्थि प्रणयिनी प्रणामस्त्वत्पादे शमिददुरिते किं न कुरुते मनस्तम्भं स्तम्भं गमयदुपकम्पं प्रणमतां सदा लोलं नीलं चिकुरजितलोलं वनिकरं गिरां दूरं स्मेरं धृतशशिकिशोरं पशुपतेः वृषां योग्यं भोग्यं तुहितगिरिभाग्यं विजयते घनश्यामान् कामान्तकमहिषि कामाक्षि मधुरान् दृशान् मातानीतान् अमृतजलशीतान् अनुपमान् भवोत्पाते भीते मयि वितरनाथे दृढभवन् मनशोके मूके हिमगिरिपताके करुणया लतानां मन्दानां भवनिगलबन्धाकुलधिया महान्ध्यं वृन्दानाम् अभिलषितसन्तानलतिकां चरन्तीं कम्पायास्तटभुवि सवित्रीं त्रिजगतां स्मरामस्तां नित्यं स्मरमथनजीवातुकरिकाम् हरा विद्या हृत्या श्रुतमदनविद्या मरकतप्रभानीला लीला परवशितशूलायुधमनाः तमः पूरं दूरं चरणनतपौरन्दरपुरी मृगाक्षी कामाक्षी कमलतरलाक्षी नयतु मे अहन्ताख्यामत्कं कबलयति हाहन्तहरिणी हठात् संविद्रूपं हरमहिषि सस्याङ्कुरमसौ कटाक्षव्याक्षेप प्रकटहरिपाश
पाषाणपटलैः इमामुच्चैरुच्चाटय झटिति कामाक्षि कृपया। बुधे वा मोगे वा तव पतति यस्मिन् क्षणमसौ कटाक्षत् कामाक्षि प्रकटजडिमक्षोदपटिमा। कथं कारं नास्मै करमुकुलचूडालमुकुटा नमो वाकं ब्रूयुः नमुचि परिपन्थि प्रभृतयः। प्रतीचीं पश्यामः प्रकटरुचिनिवारकमणि प्रभासद्रीचीनां प्रदलितषडाधारकमला। चरन्तीं सौषुम्नेपथि परपदेन्दुप्रविगलत् सुधाद्रां कामाक्षीं परिणतपरं ज्योतिरुदयाम्। जम्भारातिप्रभृतिमुकुटीः पादयो पीठयन्ती गुम्फान्वाचान् कविजनकृतान् स्वैरमारामयन्ती। शम्पालक्ष्मी मणिगणरुचा पाटलैः प्रापयन्ती कम्पातीरे कविपरिषदा जृम्भते भाग्यसीमा। चन्द्रापीडां चतुरवदनां चञ्चलापाङ्गलीलां कुन्दस्मेरां कुचभरलतां कुन्तलोद्धूतभृङ्गां मालाराते मदनशिखिनं मासलं दीपयन्तीं कामाक्षीं तां कविकुलगिरां कल्पवल्लीमुपासे। काराम्भोधप्रकरसुषमां कान्तिभिस्तर्जयन्ती कल्याणानामुदयसरणिः कल्पवल्ली कवीनां कन्दर्पारे प्रियसहचरे कल्मषाणां निहन्त्रे। काञ्चीदेशं तिलकयति सा कापि कारुण्यसीमा। पूरीकुर्वन्नुरसि जतटे चातुरीभूधराणां पाथोजानां नयनयुगले पारिपन्त्यं वितन्वन् कम्पातीरे विहरति रुचा मोघयन्मेघशैलीं कोकत्वेषं शिरसि कलयन् कोऽपि विद्याविशेषः। काञ्चीलीला परिचयवती कापि कापिञ्चलक्ष्मीः जाड्यारण्ये उत वः शिखा जन्मभूमिकृपायाः माकन्दश्रीर्मधुरकविता चातुरी कोकिलानां मार्गे भूयान् मम नयनयोः मान्मथी कापि विद्या। सेतुर्मातर्मरकतमयो भक्तिभाजाम्भवाब्धौ लीलालोलाकुवलयमयी मान्मथी वैजयन्ती। काञ्चीभूषा पशुपतिदृशां कापि कालाञ्चनाली मत्कं दुःखं शिथिलयतु ते मञ्जुलापाङ्गमाला। या मृण्मानाः कुवलयदल प्रक्रिया वैरमुद्रां या कुर्वाणा मनसि च महाराज साम्राज्यलक्ष्मीं। काञ्चीलीला विहृतिरसिके
च कमले मञ्जुमुल्लासयन्ती कम्पातीरे विलसति नवा कापि कारुण्यलक्ष्मीः। चित्रं चित्रं निजमृदुतया भर्त्सयन् पल्लवानीं पुंसान् कामान् भुवि च नियतं पूरयन् पुण्यभाजाम्। जातः शैलान्धतु जलनिधेः स्वैरसञ्चारशीलः काञ्चीभूषा कलयतु शिवम् कोऽपि चिन्तामणिर्मे। ताम्राभोजं जलदनिकटे तत्र बन्धूकपुष्पम् तस्मिन् मल्लीकुसुमसुषमां तत्र वीणानिनादम्। व्यावृण्वाना सुकृतलहरी कापि काञ्चीनगर्याम् ऐशानी सा कलयति तराम् ऐन्द्रजालं विलासम्। आहारांशं त्रिदशसदसाम् आश्रये चातकानाम् आकाशोपरि अपि च कलयन् आलयं तुङ्गमेषाम्। कम्पातीरे विहरति तराम् कामधेनुः कवीनाम्। मन्दस्मेरो मदननिगम प्रक्रिया सम्प्रदायः। आर्द्रीभूतैरविरलकृपैः आर्तलीलाविलासैः आस्थापूर्णैरधिकचपलैः अञ्जिताम्भोजशिल्पैः कान्तैर्लक्ष्मीललितभवनैः कान्तिकैवल्यसारैः काश्मल्यं नः कबलयतु सा कामकोटिकटाक्षैः। आधून्वन्त्यै तरलनयनैः आङ्गजीं वैजयन्तीम् आनन्दिन्यै निजपदजुषाम् आत्तकाञ्चीपुरायै। आस्माकीनं हृदयमखिलैः आगमानां प्रपञ्चैः आराध्यायै स्पृहयति तरामादिमायै जनन्यै। दूरं वाचां त्रिदशसदसां दुःखसिन्धुस्तरित्रम् मोहक्ष्वेलक्षितिरुहवने क्रूरधारं कुठारम् कम्पातीरप्रणयिकविभिः वर्णितोऽध्यच्चरित्रम्। शान्त्यै सेवे सकलविपदां शाङ्करं तत्कलत्रम्। खण्डीकृत्य प्रकृतिकुटिलं कल्मषम् प्रातिभश्रीशुण्डीरत्वम् निजपदजुषाम् शून्यतन्द्रं दिशन्ति। तुण्डीराख्ये महति विषये स्वर्णवृष्टिप्रदात्री चण्डी देवी कलयति रतिं चन्द्रचूडालचूडे। येन ख्यातो भवति स गृही पूरुषो मेरुधन्वा यदृक्कोणे मदननिगमप्राभवं वो भवीति यत्प्रीत्यैव त्रिजगदधिपो जृम्भते किं पचानः। कम्पातीरे स जयति महान् कश्चिदोजो विशेषः। धन्या धन्या गतिरिह गिराम् देवि कामाक्षि यन्मे निन्द्यां विन्द्यात् सपदि जडताम् कल्मषादुन्मिषन्तीम्। साध्वी माध्वीरसमधुरता भञ्जिनी मञ्जुरीतिः वाणी वेणी झटिति वृणुतात् स्वर्धुनी स्पर्धिनी माम्। यस्या वाटी हृदयकमलं कौसुमी योगभाजाम् यस्याः पीठी सततशिशिरा शीकरैर्माकरन्दैः यस्याः पेटी श्रुतिपरिचलन् मौलिरत्नस्य काञ्ची सा मे सोमा
करणमहिषी साधये काङ्क्षितानि एका माता सकलजगतामीयुषी ध्यानमुद्राम् एकाम्राधीश्वरचरणयोः एकतानां समिन्धे ताटङ्कोद्यन्मणिगणरुचा ताम्रकर्णप्रदेशा तारुण्यश्रीस्तबकिततनुः तापसी कापि बाला दन्तादन्तिप्रकटनकरी दन्तिभिर्मन्दयानैः मन्दाराणां मदपरिणतिं मथ्नति मन्दहासैः अङ्कुराभ्यां मनसि जठरोः अङ्कितोराः कुचाभ्याम् अन्तः काञ्चि स्फुरति जगताम् आदिमा कापि माता त्र्यम्बककुटुम्बिनीं त्रिपुरसुन्दरीमिन्दिरां पुलिन्दपतिसुन्दरीं त्रिपुरभैरवीं भारतीं मतङ्गकुलनायिकां महिषमर्दनीं मातृकां भणन्ति विबुधोत्तमा विहृतिमेव कामाक्षि ते महामुनिमनोनटी महितरम्य कम्पातटी कुटीरकविहारिणी कुटिलबोधसंहारिणी सदा भवतु कामिनी सकलदेहिनां स्वामिनी कृपातिशयकिङ्करी मम विभूतये शाङ्करी जडाः प्रकृतिनिर्धनाः जनविलोचनारुन्तुदाः नराजननिवीक्षणम् क्षणमवाप्य कामाक्षि ते वचस्सु मधुमाधुरीं प्रकटयन्ति पौरन्दरी विभूतिषु विडम्बना वपुषि मान्मतीं प्रक्रियां घनस्तनतटस्फुटस्फुरितकञ्जुली चञ्चलीकृतत्रिपुरशासना सुजनशीलितोपासना दृशोऽसरणिमश्नुते मम कदा नु काञ्चीपुरे परापरमयोगिनां मनसि चित्कला पुष्कला कवीन्द्रहृदये चरी परिगृहीत काञ्चीपुरी निरूढकरुणाजरी निखिललोकरक्षाकरी मनः पथदवीयसी मदनशासनप्रेयसी महागुणगरीयसी मम दृशोऽस्तु नेदीयसी धनेन न रमामहे खलजनान्न सेवामहे न चापलमयामहे भवभयान्न दूयामहे स्थिरां तनुमहेतरां मनसि किं च काञ्चीरतस्मरान्तक कुटुम्बिनीं चरणपल्लवोपासनाम् सुराः परिजना वपुर्मनसि जाय वैरायते त्रिविष्टपनितङ्गिनी कुचतटी च केलिगिरिः गिरः सुरभयो वयस्तरुणिमा दरिद्रस्य वा कटाक्षसरणौ क्षणं निपतितस्य कामाक्षि ते पवित्रय जगत्त्रयी विबुधबोधजीवातुभिः पुरत्रय विवर्तिनः पुलककञ्जुलीदायिभिः भवक्षय विचक्षणैः
व्यसनमोक्षणैर्वीक्षणैः निरक्षरशिरोमणिम् करुणयैव कामाक्षि माम् कदा कलितखेलनाः करुणयैव काञ्चीपुरे कलाय मुकुलद्विषः शुभकदम्बपूर्णाङ्कुराः पयोधरभरालसाः कविजनेषु ते बन्धुराः पचेलिमकृपारसाः परिपतन्ति मार्गे दृशो अशोध्यमचलोद्भवम् हृदयनन्दनं देहिनाम् अनर्घमधिकाञ्चि तत्किमपि रत्नमुद्योतते अनेन समरं कृता जयति शङ्कराङ्गस्थली कदास्य मम मानसम् व्रजति पेटिका विभ्रमम् परामृतज्जरी प्लुता जयति नित्यमन्तश्चरी भुवामपि बहिश्चरी परमसंविदेकात्मिका महद्भिरपरोक्षिता सततमेव काञ्चीपुरे ममान्वहमहं मतिः मनसि भातु माहेश्वरी तमो विपिनधाविनम् सततमेव काञ्चीपुरे विहाररसिका परा परमसंविदुर्विरुहे कटाक्षनिगलैर्दृढम् हृदयदुष्टदन्ताबलम् चिरं नयतु मामकम् त्रिपुरवैरिसीमन्तिनी त्वमेव सति चण्डिका त्वमसि देवी चामुण्डिका त्वमेव परमातृका त्वमपि योगिनी रूपिणी त्वमेव किल शाम्भवी त्वमसि कामकोटिजया त्वमेव विजया त्वयि त्रिजगदम्ब किं ब्रूमहे परे जननि पार्वती प्रणतपालिनी प्रातिभप्रदात्री परमेश्वरी त्रिजगदाश्रिते शाश्वते त्र्यम्बककुटुम्बिनी त्रिपदसङ्गिनी त्रिक्षणे त्रिशक्तिमयि वीक्षणम् मयि निधेहि कामाक्षि ते मनो मधुकरोत्सवम् विदधति मनीषाजुषाम् स्वयं प्रभव वैखरी विपिन वीथिकालम्बिनी अहो शिशिरिता कृपा मधुरसेनकं पातटे चराचर विधायिनी चलति कापि चिन्मञ्जरी कलावति कलाभृतो मुकुटसीमिलीनावति स्पृहावति महेश्वरे भुवनमोहने भास्वती प्रभावति रमे सदा महितरूपशोभावति त्वरावति परे सदा गुरुकृपाम्बुधारावति त्वयैव जगदम्बया भुवनमण्डलं सूयते त्वयैव करुणार्द्रया तदपि रक्षणं नीयते त्वयैव खरकोपया नयनपावके हूयते त्वयैव किल नित्यया जगति सन्ततं स्थीयते
चराचर जगन्मयीं सकलहृन्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं परापरमयीं सदा दश दिशां निशाहर्मयीं परां सततसन्मयीं मनसि चिन्मयीं शीलये। जय जगदम्बिके हरकुटुम्बिनि वक्त्ररुचा जितशरदम्बुजे घनविडम्बिनि केशरुचा परमवलम्बनं कुरु सदा पररूपधरे मम गतसंविदो जडिमडम्बरताण्डविनः भुवनजननि भूषा भूतचन्द्रे नमस्ते कलुषशमनिकम्पातीरगेहे नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते परशिवमयी पाशच्छेदहस्ते नमस्ते क्वणत्काञ्ची काञ्चीपुरमणिविपञ्ची लयझरी शिरः कम्पा कम्पा वसतिः अनुकम्पा जलनिधिः घनश्यामा श्यामा कठिनकुचसीमा मनसि मे मृगाक्षी कामाक्षी हरनटन साक्षी विहरतात् समर विजय कोटि साधकानन्ददाटी मृदुगुण परिपेटी मुख्य कादम्बवाटी मुनिनुत परिपाटी मोहिता जाण्डकोटी परमशिव वधूटी पातु मां कामकोटी इमं परवरप्रदं प्रकृतिपेशलं पावनं परापरचिदाकृति प्रकटनप्रदीपायितं स्तवं पठति नित्यदा मनसि भावयन्नम्बिकां जपैरलमलं मखैः अधिकदेहसंशोषणैः